छन्दागुषिजग्निरे तस्माद्यदुस्तस्माद्जायत अजायन्तदेगो भयादतः गावोहजग्निरे तस्माद्जाता अजापयः तज्जग्नं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त सद्यारेखयश्च जे काम्यदधुः कथिताव्यकल्पयन्ना मुखं किमस्यासीत् किं बाहो किमूरोपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ओरोदस्य तद्वैश्यः पदभ्यागोढोद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षघोषे शृणोर्द्योः समवर्तत पदव्यां भूमिदर्शः स्तोत्रा तथा लोकान् अकल्पयन् तत्पुरुषेण विघादेवा जज्ञमदन्मदापथन्धोऽस्यासीदाजङ्घ्रिग्म इद्वः शरद्भिः सप्तास्यासन् परिद्धय स्त्रीः सप्तसमिदः कृताः देवाज्जद्यग्नन्दन्वाना अपदनन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः स चन्दरत्र पूर्वे साध्याः सन्ति देवाः ओमद्भ्यः सम्रदः पृथिव्यैरधाद्य विश्वकर्मणः समवर्धदाग्रे तस्य द्रष्टाविदधद्रूपमेति तन्मर्त्यस्य देवध्वमाजानमग्रे वेदाहमेदं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वा त्रिमेत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमान बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुजाय ब्राह्मये रुचं ब्रह्मन् जनयन्तो देवा अग्रे तदब्रुवन्नस्त्वेवं ब्रह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं मा ऐषणन्निकाणामुम्मैखाण सर्वलोकं मैखाण श्रीं ॐ श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ हिरण्यवर्णामरिणीं सुवर्णचतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीमनावगामिनीं यस्यामिरण्यविन्देयं गामश्वां पुरुषानः अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीमादेवीर्जुषदाम् स्मितां हिरण्यं प्राकारां आर्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रिया चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामृदारां तां पद्मिनीं क्षणं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसो दीजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नूदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः देवसखा कीर्तिश्च मणिना सह
प्रादुर्भूतो सुराज्यस्मिन् कीर्तिमृद्धिं ददातु मे शुक्तिपासामलं ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमा समृद्धिं च सर्वाङ्गृणुत मे गृहात् नन्दद्वारां दुराधर्षां नित्यपुष्टां करेषुणीम् ईश्वरीं सर्वभूतानां तामिहोपहविये श्रियाम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्या मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्धानि चिक्लिता वस मे गृहे नीच देवीं मातरां श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमणभगामिनीं यस्यां हिरण्यां प्रभूतां गावो दास्योश्वान् विन्देयां पुरुषानः यशृचि प्रेतो भूत्वा जुह्यादाज्यमन्वहां सुक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ચાલો હવે બબ્બે દાણા ચોખાના પધરાવતા જાઓ ભગવાન ઉપર બબ્બે દાણા ચોખાના ભગવાન ઉપર પધરાવતા જાઓ ઓમ આ કૃષ્ણે નરજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યંચ હિરણ્યયેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન ॐ इमं देवा असवत्नघोषो अध्वं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रसेन्द्रियाय इमम मुख्यपुत्रममुख्ये पुत्रमस्ये विष एकभूमि राजा सोमोऽस्माकं ब्राह्मणानग्नुराजा ॐ अग्निर्मूर्धा दिवः ककुक्पतिः पृथिव्या अयं मा अपागुरेता गुसिजिन्वति अमुद्बुद्ध्य स्वाग्ने प्रतिजाग्रहीत्वमिष्टावूर्धे सघ्नो सृजेधामयञ्जा असमेन्धतस्य अद्युत्तरसमेन् विषवे देवाजजमानच्च सीदता ॐ बृहस्पते अतियदर्जो अरेहाद्युमद्विभाति क्रतुमज्जने खूचद्देदय च वसरेत प्रजा तदस्मासु द्रविणन् देहि चित्रम् ओमन्नात् परिश्रुतो रसं ब्रह्मणा व्यपिबक्षत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानगो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु षण्णो देवीरविष्टय आपो भवन्तु पीतये सञ्जोरविस्रवन्तु नः ॐ कया नश्चित्र आभुवदूती सदा वृदः सखा कया शचिष्टया वृता ॐ केतुं गृणवन्नकेतवे पेशो मर्या अपेशसे समूखद्भिरजा यथाः त्र्यम्बकञ्जजामहे सुगन्धिं पुष्टिवर्धनं मावृर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे वर्ष्वे नक्षत्राणि रूपमश्विनो व्यात्तम् ईषणन्निखाणामुम् इखाण सर्वलोकम् इखाण ॐ जदग्रन्थः व्रतमञ्जायमान उद्यन् समुद्रादुत्वा पुरीकातशेणस्य पक्षा हरिणस्य बाहू उपस्तुत्य मही जातन्ते अर्वन्ना ॐ विष्णो धराटमसे विष्णोः नप्त्रस्थो विष्णोः धूरसे विष्णो ध्रुवसे वैष्णवमसे विष्णवे त्वा ॐ
आ ब्रह्मन् ब्रह्मणो ब्रह्मवर्चसि जायतामाराष्ट्रे राजन्यः शूर इखव्यो दिव्याधि महारथो जायतान्दोग्ध्रि तेनुर्वोढा नड्वानाशुः सप्तिः पुरन्निर्जोखा जिष्णुरथेष्ठाः सभेयो जुवास्य जजमानस्य वीरो जायतान्निकामे निकामे नः पर्जन्यो वरेखतु फलवत्यो न ओखधयः पच्यन्तां जोगक्षेमो नः कल्पताम् ॐ सजोगा इन्द्रसगणो मरुद्भिः सोमं पिबवृत्रः शूरविद्वान्न जहि शत्रुं रपमृदो नुदस्वाता भयं कृणुहि विश्वतो नः उपयामगृहीतोऽसीन्द्राय त्वा मरुत्व एकतेजो निरीन्द्राय त्वां दुष्टतमम् ओम झमाय त्वांगिरस्वते विद्रमते जय हो। स्वाहा जय हो। स्वाहा कर्माय स्वाहा कर्मः पित्रे ओंकारे खिरसि समुद्रशत्या शिक्त्या उन्नयामि समापो अद्भिरग्मत समोखधिभिरोखधिः चित्रावसो स्वस्ति ते पारमशीय अग्निं दोदं पुरोदधे हव्यवाहमुपब्रुवे देवां आसादयादिह ॐ आपो इष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे ॐ स्यो न पृथिविनो भवानक्षरा निवेशनि यच्छानः शर्म सप्रथाः ओमिदं विष्णुर्वेदग्रमे द्रेधानि दधे पदं समूढमस्य वाग्घुसुरे स्वाहा ॐ त्रातारमिन्द्रमवितारमिन्द्रघ्नो हवे हवे सुअवघ्नो शूरमिन्द्रं हव्यामि शक्रं पुरहूतमिन्द्रघ्नो स्वस्ति नो मघ्वादातिन्द्रः आदित्यैरास्नासेन्द्रान्या उष्णीकः पूखासि धर्माय दिक्वा ॐ प्रजापतेन त्वदेदान्यन्यो विश्वारूपाणि भरिता बभूव तत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञुष्यामवदयोरयीणाम् ॐ नमोऽस्तु सर्वेभ्यो जे के च पृथिवी मनोजे अन्तरिक्षे जे दिवि देभ्यः सर्वेभ्यो नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवः स बुध्न्या उपमा अस्य विष्ठाः सतश्च जोनिमसतश्च विवः ॐ गणानान्वा गणवद्गो हवामहे प्रियानान्वा प्रियवद्गो हवामहे निधीनान्वा निधिवद्गो हवामहे वसो मम आहमजानि गर्भदमात्मजाधि गर्भदम् ॐ अम्बे अम्बिके बालिके नमानयदि कश्चन स सत्यश्वकः सुभद्रिकां कां पीलवासिनीम् ॐ वायो जयते सहस्रिणो रथा सस्ते भिरागहि नियुत्वान् सोमपीतये ॐ घृतं घृतपावानः पिबतवसाम्बस पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशः प्रदिश आदिशो विदिश उद्दिशो दिव्यः स्वाहा ॐ जावाङ्गषा मधुमत्यश्विनाधोन्नृतापतितया जगनं मिमिक्षतम् ॐ वास्तुष्पदे प्रतिजान्यस्मान् स्वावेशो अनमिवो भवानः जत्वे महे प्रतितन्नो जुगस्वसन्नो भवद्विपदे शाञ्चतुःपदे ॐ न हि स्पशमविदन्यन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः एमे नमवृधन्नमृता अमर्त्यन् वैश्वानरक्षत्रजित्याय देवाः ॐ द्रातारमिन्द्रमवितारमिन्द्रगो हवे हवे सुहवगो शूरमिन्द्रम् हव्यामि शुक्रं पुरहूतमिन्द्रगो
સ્વસ્તિ નો મઘવદ્ધાત્વેન્દ્રઃ ઓમ દ્વન્નો અગ્ને તવ દેવ પાયુર્મઘો નો રક્ષતન્વસ્વન્ત્યત્રાતાદોગસ્ય તનયે ગવામસ્ય નિમેઘગો રક્ષમાણસ્તવ વ્રતે जमायित्वाङ्गिरस्वदे पित्रे मदे स्वाहा स्वाहा घर्माय स्वाहा घर्मः पित्रे ॐ असुन्वन्तमजमानमिच्छस्तेऽन्यस्येर्यामन्विः तस्करस्य अन्यमस्मद्विच्छसात इत्या नमो देवि निरते तुभ्यमस्तु ॐ तत्त्वाजामि ब्रह्मणा वन्दमानस्तदाशास्ते जजमानो हविर्भिः अहेडमानो वरुणे हवोद्योरुषगो समान आयुः प्रमुखीः ओम आनो नियुद्भिः शदिनीभिरद्भरग्नो सहस्रिणीभिरूपयाहि जगन्नाम्बा वायो अधमेन्दवने मादयस्वजूयम्बाद स्वस्तिभिः सदा नः ॐ वायग्नो सोमव्रदेतमनस्तनूखुविव्रतः प्रजावन्तः सचेमहि ॐ तमीशानं जगतस्तु स्कस्पतिन्देयं जिन्वमवसे हूमहे वयं पूखानो जराभेदसामसद्वृद्धे रक्षिता पायुरतप्तः स्वस्ताये ॐ अस्मे रुद्रा मे हना पर्वतासो वृत्रहत्ये वरहूतौ सजोखाः च शग्गोस्तते स्तुवते दायि पज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ शोनावृथिविनो भवान् रक्षरानिवेशनी जच्छानः धर्मसप्रधाः ॐ त्र्यम्बकाञ्जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृतात् नमः पार्वतीपदये हर हर महादेव ચાલો બધા બ્રાહ્મણો યજ્ઞ કુંડની અંદર અગ્નિ પ્રગટાવવાની વ્યવસ્થા કુલર કરી બંધ આપજો. કરજો બધાય કુલર બંધ કરાવી આપો અને અગ્નિ પ્રગટાવવાની વ્યવસ્થા કરાવી આપો. કુંડમાં અગ્નિ પ્રગટાવવાની વ્યવસ્થા કરાવી આપો. ધાર્મિક ભાઈ જવતલ કોઈને આપ્યા નથી હો. ચાલુ અપાય ચાલુ છે આપવાના ઓકે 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 એક ચોપડી નો ખોલી એમાં હું શું કરું? મેં તને આપ્યું છે મશીન, બધું આ નાખીને આપ્યું તને. તો આ બધા કરતા સ્પેશિયલ સુવિધા તને આપી. સાચી વાત છે કરીને મારે માથે તાજ પહેરાવો ને. ના રે ના, ના ભટકે આવી જાય તો માણસ કેવો છે એના ઉપર આધાર હોય, બાકી આવી જાય. અમે કર્યા ઘણા એવા યજ્ઞો, પ્રતિષ્ઠા અને શતચંડી ને એવા યજ્ઞો હોય ને એમાં મંથાગ્નિની જરૂર પડે. હવે આમાં એક જ દિવસની અંદર 3-4 વખત અગ્નિ પ્રગટાવવાનો હોય તો તમે શું કરો? કટકે હવન હાલતો હોય તો તમે શું કરો? અને એ મોટો યજ્ઞ હોય અને પછી પેલા બ્રહ્માજીને તમને દેખાડ્યા હતા, ત્યાં બ્રહ્માજીને ઘડા પાસે પગે લાગી જાઓ.
દક્ષિણ તો બ્રહ્માસનાય નમઃ નમસ્કારાન સમર્પયામિ. હવે 4 આહુતિ આપો. મનસામ ધ્યાત્વા ઓમ સ્વાહા. સ્વાહા પ્રજાપતે નમઃ. ઓમ ઇન્દ્રાય સ્વાહા. ઓમ અગ્નયે સ્વાહા. સોમાય સ્વાહા. હવે 1 ચમચી પાણી જે છે એ ત્યાં ભગવાનની છબી પાસે છોડી જવાનું છે. ઇદમ સંપાદિતમ સમિધતિ લચરુ આજ્ય હવનીય દ્રવ્ય યા યક્ષમાણ દેવતાઃ તાભ્યસ્તાભ્યો મયા પ્રિત્યક્તન. નમઃ. પાછું 1 ફૂલ જે છે એ અગ્નિ ભગવાન પાસે મૂકી જાઓ. શાંતિ કે વરદનામાગ્નયેન વાગંધાક્ષત પુષ્પાણીમ સમર્પયામિ. હવે પતિ પત્ની બંને જણાએ હોમ કરતા જવાનો છે. ગણાનાંતવા ગણપતિ ગું હવામહે પ્રિયાનાંતવા પ્રિયપતિ ગું હવામહે નિધિનાંતવા નિધિપતિ ગું હવામહે વસો મમ મજાની ગર્ભદમાત્મજાસી ગર્ભદમ્મા. સ્વાહા. બહેનોને જવતલ આપ્યા હોય તો હાથ હું અડાડવાના. જવતલ હોમો. હા. ઓમ પ્રાણાય સ્વાહા. ઓમ અપાનાય સ્વાહા. ઓમ વ્યાનાય સ્વાહા. ઓમ સમાનાય સ્વાહા. કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેના દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. ઓમ કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ ભર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. ઓમ કૃષ્ણેન તરસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. ઓમ કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. ઓમ કૃષ્ણેન રજસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. ઓમ કૃષ્ણેન તરસા વર્તમાનો નિવેશયન અમૃતમ મર્ત્યં ચ હિરણ્યેન સવિતારથેન દેવો જાતિ ભુવનાનિ પશ્યન્ન. સ્વાહા. સ્વાહા બોલવાનું હો બધાએ. ક્ષત્રાય મહોદય જ્યેષ્ઠાય મહોદય જાન રાજ્યાય ઇન્દ્રસ્યેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમુખ્ય પુત્રમસે વિષય કવોમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. ઓમ ઇમં દેવા અસપત ઘોષોધમ મહતિક્ષત્રાય મહતે જ્યેષ્ઠ્યાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્યે વિષ એકવોમિ રાજા સોમોસ્માકં બ્રહ્મણા નાગુરાજા. સ્વાહા. ઓમ ઇમં દેવા સપત્નગો સુવધ્વં મહતે ક્ષત્રાય મહતે જ્યેષ્ઠાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્તે વિષય કવોમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. ઓમ ઇમં દેવા સપત્નગો સુવધ્વં મહતે ક્ષત્રાય મહતે જ્યેષ્ઠાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્યે વિષય કવોમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. દેવા સવત ગોસ્વદ્વમ મહતે ક્ષત્રાય મહતે જ્યેષ્ઠાય મહતે જાનરાજ્યાય ઇન્દ્રસ્યેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્યે વિષ એકભૂમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. ઓમ ઇમં દેવા અસવત ઘોષોધમ મહતિક્ષત્રાય મહતે જ્યેષ્ઠ્યાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્યે વિષ એકભૂમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. ઓમ ઇમં દેવા સપત્નગો સુવધ્વં મહતે ક્ષત્રાય મહતે જ્યેષ્ઠાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્તે વિષય કવોમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. ઓમ ઇમં દેવા સપત્નગો સુવધ્વં મહતે ક્ષત્રાય મહતે જ્યેષ્ઠાય મહતે જાનરાજ્યાય ઇન્દ્રસેન્દ્રિયાય ઇમમ મુખ્ય પુત્રમસ્યે વિષય કવોમિ રાજા સોમોસ્માકં બ્રાહ્મણા નાગુરાજા. સ્વાહા. સ્વાહા બોલતા જાઓ. ચાલુમાં પાણી પીતા જાઓ. અપાગુરેતા ગુસજિન્વતિ. સ્વાહા. સ્વાહા. ઓમ અગ્નિર્બુદ્ધાદિવઃ ગુગુત્પતિઃ પૃથિવ્યા અયમ અપાગુરેતા ગુસજિન્વતિ. સ્વાહા. ઓમ અગ્નિર્મૂર્ધા દિવઃ ગગુપતિઃ પૃથિવ્યા અયમ અપાગુરેતા
अपागुरेतागुसि जिन्वते स्वाहा ओम अग्निमूर्धादिवः ककुपतिः पृथिव्या अयम् अपागुरेतागुसि जिन्वते स्वाहा अग्निर्मूर्धादिवः गकुत्पतिः पृथिव्या अयम् अपागुरेतागुसि जिन्वते स्वाहा ओम अग्निर्बुद्धादिवः ककुत्पतिः पृथिव्या अयम् अपागुरेतागुसि जिन्वते स्वाहा ओम अग्निर्मूर्धादिवः ककुपतिः पृथिव्यायम् अपागुरेतागुसि जिन्वते स्वाहा अग्निमूर्धादिवः ककुपतिः पृथिव्या अयम् अपागुरेतागुसि जिन्वते स्वाहा उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सग्गुसृजेतामयं च अस्मिन् सदस्ये अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदतः स्वाहा ओम उद्बुद्धे स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सद्गुंसृजेतामयं च अस्मिन् सदस्ते अद्युत्तरस्मिन् विश्वे देवा यजमानस्य सीदतः स्वाहा ओम उद्बुद्धस्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सद्गोषजेतामयं च अस्मिन् सदस्ते अद्युतरस्मिन् विश्वे देवा जजमानश्च सीदत स्वाहा ओम उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सग्गोसृजेतामयं च अस्मिन् सदस्ये अद्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदतः स्वाहा उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सग्गुसृजेतामयं च अस्मिन् सदस्ये अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदतः स्वाहा ओम उद्बुद्धे स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सद्गुंसृजेतामयं च अस्मिन् सदस्ते अद्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदतः स्वाहा ओम उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सद्गोषजेतामयं च अस्मिन् सदस्ते अद्युतरस्मिन् विश्वे देवा जजमानश्च सीदत स्वाहा ओम उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सग्गुंसृजेतामयं च अस्मिन् सदस्ये अद्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदतः स्वाहा बृहस्पते अति अदर्जो अर्हाद्य मद्विवादिक्रतुमज्जने को जदिदयच्छवसरत प्रजात तदस्मासु द्रविणान् देहि चित्रं स्वाहा ओम बृहस्पते अति दर्जो अर्हाद्युमदिवादिकृतुमज्जने खोजद्देदयच्छ वसरत प्रजात तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम बृहस्पते अदे अदर्जो अर्हाद्युमद्विवादिकृतुमज्जने खोजदेदयच्छ वसरत प्रजात तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम बृहस्पते अति अदर्जो अर्हाद्युमद्विवादिकृतुमज्जने खोजदीदयच्छवसरत प्रजात तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम बृहस्पते अति अदर्जो अर्हाद्युमद्विवादिक्रतुमज्जने को जदिदयच्छवसरत प्रजात तदस्मात् द्रविणान् देहि चित्रं स्वाहा बृहस्पते अति अदर्जो अर्हाद्युमद्विवादिकृतुमज्जने खोजद्देदयच्छ वसरत प्रजा तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम बृहस्पते अदे अदर्जो अर्हाद्युमद्विवादिकृतुमज्जने खोजदेदयच्छ वसरत प्रजात तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम बृहस्पते अति अदर्जो अर्हाद्युमद्विवादिकृतुमज्जने खोजदीदयच्छ वसरत प्रजात तदस्मासु द्रविणं देहि चित्रं स्वाहा ओम अन्नात् परिश्रुतरसं ब्रह्मणा व्यपिबक्षत्रं पयः सोमं प्रजापतिः रतेन सत्यमेन्द्रियं विपानघो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओम अन्नात् परिसुतो रसं ब्रह्मणा व्यपिबक्षत्रन्वयः सोमं प्रजापतिः श्रेतेन सत्यमिन्द्रियं विपानघो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओम अन्नात् परिश्रुतो रसं ब्रह्मणावपि बक्षत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानगो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओम अन्नात् परिश्रुतो रसं ब्रह्मणा व्यपिबक्षत्रं वयः सोमं प्रजापतिः ऋतेन
तेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा परिश्रुतो रसं ब्रह्मणाव्यविवक्षत्रं वयः सोमं प्रजापतिः रतेन सत्यमेन्द्रियं विपानगो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओमन्नात् परिसुतोरसं ब्रह्मणाव्यपिबशत्रन्वयः सोमं प्रजापतिः रेतेन सत्यमिन्द्रियं विपानघो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओमन्नात् परिशुद्धो रसं ब्रह्मणा व्यपिबक्षत्रं पयः सोमं प्रजापतिः रेतेन सत्यमिन्द्रियं विपानगो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा ओमन्नात् परिश्रुतो रथं ब्रह्मणा व्यभिभद्रं वयः सोमं प्रजापतिः रेतेन सत्यमिन्द्रियं विपानघो शुक्रमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु स्वाहा शन्नो देवी रविष्टय आभो भवन्तु पीतये संयोरविश्रवन्तु नः स्वाहा ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः स्वाहा ॐ शन्नो देवीरविष्टय आपो भवन्तु पीतये संयोरविस्रवन्तु नः स्वाहा ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये धण्ढोरभिस्रवन्तु नः स्वाहा शन्नो देवी रविष्टय आपो भवन्तु पीतये संयोरविश्रवन्तु नः स्वाहा ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः स्वाहा ॐ शन्नो देवीरविष्टय आवो भवन्तु पीतये संयोरविस्रवन्तु नः स्वाहा ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये धण्ढोरभिस्रवन्तु नः स्वाहा कया निश्चिद्र आभुवदूति सदा वृदः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नश्चित्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नचित्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नचिद्र आभुवदूते सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नश्चिद्र आभुवदूति सदा वृदः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नश्चित्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नचित्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा ॐ कया नचिद्र आभुवदूति सदा व्रतः सखा कया सचिष्टया व्रता स्वाहा केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्विरजा यदाः स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिर्जा यथा स्वाहा केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजा यथा स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजा यथा स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्विरजा यथाः स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिर्जा यथा स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजा यथा स्वाहा ॐ केतुं गृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजा यथा स्वाहा
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा ॐ श्रीश्च दे लक्ष्मीश्च वक्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यादम्भ इष्टान्निखाणमयिखाण सर्वलोकमयिखाण स्वाहा ॐ श्रीश्च दे लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इषणन्निखाण मुम्म इखाण सर्वलोकम् इखाण स्वाहा ॐ श्रीश्च दे लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम् ऐषणन्निखाण मुम्म इखाण सर्वलोकम् इखाण स्वाहा ॐ श्रीश्च दे लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् ऐषणन्निखाण मुम्म इखाण सर्वलोकम् मयिखाण स्वाहा ग्रन्थः प्रथमं जायमानोद्यत्समुद्रादुतवापुरीखादशेनस्य वक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्वन्न स्वाहा ॐ जदग्रन्थः प्रथमं जायमान उद्यन् समुद्रादुतवापुरीखादक्षेणस्य वक्षा हरिणस्य बाहून् उपस्तुतन्महिजा तन्ते अर्वन्न स्वाहा ॐ जदग्रन्थः प्रथमं जायमान उद्यन् समुद्रादुतवापुरीखादशेनस्य वक्षा हरिणस्य बाहु उपस्तुत्यं महिजातन्ते अर्वन्न स्वाहा ॐ जदग्रन्थः प्रथमं जायमान उद्यन् समुद्रादुतवापुरीखादशेनस्य वक्षा हरिणस्य बाहु उपस्तुत्यं महिजातन्ते अर्वन्न स्वाहा ॐ विष्णोरराटमसि विष्णोः स्नाप्त्रेस्तो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा स्वाहा ॐ विष्णोरराटमसि विष्णोः स्नप्रेस्तो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवसि विष्णवे त्वा स्वाहा ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा स्वाहा ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा स्वाहा નામી અનામી સંતો મહંતોનું સ્વાગત કરીએ છીએ નમઃ પાર્વતી પદયે હર હર મહાદેવ હર ओम आ ब्रह्मणो ब्रह्मवर्चसि जायता महाराष्ट्रे राजन्यः शूर एकव्यो दिव्याधि महारथो जायतान्दोग्धिर्धेनुर्वोढा गड्वानाशुः सप्तिः पुरन्दिर्जोघारिष्णुरथेष्टाः सभेयो युवास्य यजमानस्य वीरो जायतान्निकामे निकामेनः पर्जन्यो वरेखतु फलवत्यो न ओघदयः पच्यन्तां योगक्षेमो नः कल्पतां स्वाहा ॐ ब्रह्मणो ब्रह्मवर्चसि जायता महाराष्ट्रे राजन्यः शूर इक्खव्यो दिव्याधि महारथो जायतान्दोग्ध्रेदनुर्वोढान्नड्वानाशुः सप्तेः पुरन्निर्जोखा जिष्णुरथेष्ठाः सभेयो जुवास्य जजमानस्य वीरो जायत
निकामे निकामे नः पर्जन्यो वरेखतु फलवत्यो न ओखदयः पच्यन्तां जोगक्षेमो नः कल्पतां स्वाहा ओम ब्रह्मन् ब्रह्मणो ब्रह्मवर्चसि जायतामाराष्ट्रे राजन्यः शूर इकव्योतिव्याधिमहारथो जायतान्दोग्रीर्धेनुर्वोढा नड्वा नाशोः सप्तिः पुरन्दिर्जोगा जिष्णुरथेष्ठाः सवेयोजुवास्य यजमानस्य वीरो जायतान्निकामे निकामे नः पर्जन्यो वरेखतु फलवत्यो न ओखदयः पच्यन्तां जोगक्षेमो नः कल्पतां स्वाहा ओम ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायतामाराष्ट्रे राजन्यः शूर इकव्योधिव्याधिमहारथो जायतान्दोग्धीर्धेनुर्वोढा नड्वानाशुः सप्तिः पुरन्दिर्जोगा जिष्णुरधेष्टाः सभेयोजुवास्य जजमानस्य वीरो जायतान्निकामे निकामे नः पर्जन्यो वरेखतु फलवत्यो न ओखदयः पच्यन्तां योगक्षेमो नः कल्पतां स्वाहा सजोखा इन्द्र सगणो मरुद्भिः सोमां बिभ्रवित्रः शूरविद्वान् जहि शत्रुम्रपमृदोनुदस्वाथ भयं कृणुहि विश्वतो नः उपयामगृहीतोऽसीन्द्रायित्वा मरुत्वद एकतेजो निनिन्द्रायित्वा मरुत्वदे स्वाहा ॐ सजोखा इन्द्र सगणो मरुद्भिः सोमं बिभ्रवित्रः शूरविद्वान् जय शत्रुन्रपमृदो नुदस्वाथा भयं कृणुहि विश्वतो नः उपयामगृहीतोऽसीन्द्रायत्वा मरुत्वत एकतेजो निरिन्द्रायत्वा मरुत्वदे स्वाहा ॐ सजोगा इन्द्र सगणो मरुद्भिः सोमं बिभवृत्रः शूरविद्वान् जहि शत्रुम्रपमृदो नुदस्वाधा भयं कृणुहि विश्वतो नः उपयामगृहीतोऽसीन्द्रायत्वा मरुत्वत एकतेजो निरिन्द्रायत्वा मरुत्वते स्वाहा ॐ सजोगा इन्द्र सगणो मरुद्भिः सोमं बिभवृत्रः शूरविद्वान् जहि शत्रुरपमृदो नुदस्वाधा भयं कृणुहि विश्वतो नः उपयामगृहीतोऽसीन्द्रायत्वा मरुत्वद एकतेजो निरिन्द्रायत्वा मरुत्वदे स्वाहा जमायित्वाङ्गिरस्वदे पित्रे मते स्वाहा स्वाहा घर्माय स्वाहा घर्मः पित्रे स्वाहा ॐ जमायत्वाङ्गिरस्वदे पितृमते स्वाहा स्वाहा घर्माय स्वाहा घर्मः पित्रे स्वाहा ॐ जमाय त्वाङ्गिरस्वते पितृमदे स्वाहा स्वाहा कर्माय स्वाहा कर्मः पितरे स्वाहा ॐ जमाय त्वाङ्गिरस्वते पितृमते स्वाहा स्वाहा कर्माय स्वाहा कर्मः पित्रे स्वाहा ओंकारे खिरसि समुद्रस्य द्वाक्षित्या उन्दयामि समापो अग्निरग्मत समोखदिभिरोखदिः स्वाहा स्वाहा ओंकारे गिरसि समुद्रश्वत्या शक्त्या उन्नयामि समापो अद्भिरग्मत समोखदिभिरोखदिः स्वाहा ओंकारे गिरसि समुद्रस्य त्वाक्षित्या उन्नयामि समापो अद्भिरग्मद समोखदिभिरोखदिः स्वाहांकारखिरसि समुद्रस्य त्वाक्षित्या उन्नयामि समापो अद्भिरग्मद समोखदिभिरोखदिः स्वाहा ओम
चित्रा स्वाहा बोलो। स्वस्ति दे पारमशीया स्वाहा। ओम चित्रावसो स्वस्ति देवारमशीय स्वाहा। ॐ चित्रावसो स्वस्ति ते पारमशीय स्वाहा। ओम चित्रावसो स्वस्ति दे पारमशीया स्वाहा। इन्दूताम्बुरो ददे हव्यवाहमुप्रबुहे देवावासादयादिह स्वाहा। ओम अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवां आसादयादिह स्वाहा। ॐ अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवाम् आसादयादिह स्वाहा। ओम अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवां आसादयादिह स्वाहा। आपोष्टामयो भुवस्तान ऊर्जे ददातन महेरणाय चक्षसे स्वाहा। ओम आपोष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे स्वाहा। ॐ आपोहिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे स्वाहा। ओम आपोष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे स्वाहा। ॐ स्योना पृथिविनो भवान् रक्षरा निवेशने यच्छानः सर्वसप्रदाः स्वाहा। ओम स्योना पृथिविनो भवान् रक्षरा निवेशनी चच्छानः शर्म सप्रथाः स्वाहा। ॐ स्योना पृथिविनो भवान् रक्षरा निवेशनि गच्छानः शर्म सप्रथाः स्वाहा। ओम योना पृथिविनो भवाडक्षरा निवेशनि जच्छानः धर्मसप्रदाः स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वाग्गुसुरे स्वाहा। ओम इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वाग्गुसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वाग्गुसुरे स्वाहा स्वाहा। ओम इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वाग्गुसुरे स्वाहा। इन्द्राधारमेन्द्रमविधारमेन्द्रघो हवे हवे सुहवघो शूरमेन्द्रं विद्यामि शुक्रं पुरहुतमेन्द्रघो स्वस्ति नो मघवाधात्वेन्द्रः स्वाहा। ओत्रादारमिन्द्रमविदारमिन्द्रघो हवे हवे सुहवघो शूरमिन्द्रं हव्यामि शक्रं पुरहूतमिन्द्रघो स्वस्ति नो मघवाध्वतीन्द्रः स्वाहा। ओत्रादारमेन्द्रमविदारमेन्द्रगो हवे हवे सुहवगो शूरमिन्द्रं हव्यामि चक्रं पुरहूतमिन्द्रगो स्वस्ति नो मघवाद्धात्वेन्द्रः स्वाहा। ओम राधारमेन्द्रमविदारमेन्द्रगो हवे हवे सुहवगो शूरमेन्द्रं वय्यामि शक्रं पुरहूतमिन्द्रगो स्वस्ति नो मघवाधात्वेन्द्रः स्वाहा। आदित्यैरास्नासेन्द्राण्या उष्णीखः पूखासि घर्माय दीख्वा स्वाहा। ओम आदित्यैरस्नासिन्द्राण्या उष्णीखः पूखासि कर्मा जदिख्व स्वाहा। ॐ आदित्यैरास्नासेन्द्राण्या उष्णीखः पूखासि धर्माय दीख्व स्वाहा। ओम आदित्यैरास्नासेन्द्राण्या उष्णीखः पूखासि घर्माय दीख्वा स्वाहा। ॐ प्रजापते नत्वदेतान्यो विश्वारूपाणि परिता बभूव
चित्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञो श्यामपतयो रयीणां स्वाहा ॐ प्रजापतेन त्वदेतानन्यो विश्वारूपाणि परिता बभूव चित्कामास्ते जुहुमस्तन्नो अस्तु यज्ञो श्यामपतयो रयीणां स्वाहा ॐ प्रजापतेन त्वदेतानन्यो विश्वारूपाणि परिता बभूव जत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञो श्यामपतयो रयीणां स्वाहा ॐ प्रजापतेन त्वदेतान्यो विश्वारूपाणि परिता बभूव जत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञो श्यामपतयो रयीणां स्वाहा ॐ नमोऽस्तु सर्वेभ्यो जे के च पृथिवी मनो जे अन्तरिक्षे जे दिवि तेभ्यः सर्वेभ्यो नमः स्वाहा ॐ नमोऽस्तु सर्वेभ्यो स्वाहा जे बोलो। के च पृथिवी तो फलाना मनो से। जे अन्तरिक्षे जे दिवि तेभ्यः सर्वेभ्यो नमः स्वाहा ॐ नमोऽस्तु सर्वेभ्यो जे के च पृथिवी मनो जे अन्तरिक्षे जे देवी देभ्यः सर्वेभ्यो नमः स्वाहा ॐ नमोऽस्तु सर्वेभ्यो जे के च पृथिवी मनु जे अन्तरिक्षे जे दिवि देभ्यः सर्वेभ्यो नमः स्वाहा ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विषीमतः शुरुजो वेन आवः सबज्ञा उपमा अस्य विष्टाः सतश्च जोनिमसतश्च विवः स्वाहा ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवः स बुद्ध्या उपमा अस्य विष्टाः सतश्च जोनिमसतश्च विवः स्वाहा ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवः स बुध्न्या उपमा अस्य विष्टाः सतश्च जोनिमसतश्च विवः स्वाहा ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवः सावज्ञा उपमा अस्य विष्टाः सतश्च जोनिमसतश्च विवः स्वाहा ॐ गणानान्त्वा गणपतिगो हवामहे प्रियाणान्त्वा प्रियपतिगो हवामहे निधीनान्त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम स्वाहा ॐ गणानन्त्वा गणपतिघ्नो हवामहे प्रियाणन्त्वा प्रियपतिघ्नो हवामहे निधीनान्त्वा निधिपतिघ्नो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम स्वाहा ॐ अम्बे अम्बिकें बालिके नमानयति कश्चन स सत्यश्वकः सुभद्रिकां कां पीलवासिनीं मा स्वाहा ॐ अम्बे अम्बिकां बालिके नमानयति कश्चन स सत्यश्वकः सुभद्रिकां कां पीलवासिनीं स्वाहा वायोजेते सहस्रिणो रथा सस्ते विरागहि नियुत्वां सोमविदये स्वाहा ॐ वायोजेते सहस्रिणो रथा सस्ते भिरागहि नियुत्वन् सोमपीतये स्वाहा ॐ घृतं घृतभावानः पिबदवसां वसा पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशः प्रदिश आदिशो विदिश उद्दिशो दिग्भ्यः स्वाहा ॐ घृतं घृतभावानः पिबदं वधं
वधापवानः विवदन्तर्गस्य विरथिद्वाहादिशः प्रदिश आदिशो विद्दिश उद्दिशो दिग्भ्यः स्वाहा वाङ्गशा मधुमत्यश्विना सुनृतावती तया जज्जामि मिक्षतां स्वाहा ॐ जावाङ्कशा मधुमतिष्विना सुनृतावती तया जग्नं मे मिक्षतं स्वाहा ॐ वास्तोष्पदे प्रतिजानीयस्मान् स्वावेशो अनमीवो भवानः रत्वे महे प्रतितन्नो दुःखस्वशन्नो भवद्विपदेशं चतुष्पदे स्वाहा ॐ वास्तोस्पदे प्रतिजानीयस्मान्मावेशो अनमीवो भवानः यद्वे महे प्रतितन्नो दुःखस्वशन्नो भवद्विपदे पञ्चदुःपदे स्वाहा हि स्पशमविदन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः हेमेनमवृधन्नमृता अमर्त्यं वैश्वानरं क्षेत्रजित्याय देवाः स्वाहा ॐ न हि स्पशमविद्यन्यन्यमस्माद्वैश्वानरात् पुर एतारमग्नेः एमेनमवृधन्नमृता अमर्त्यन् वैश्वानरन् क्षेत्रजित्याय देवाः स्वाहा ॐ त्रादारमिन्द्रमवितारमिन्द्रगो हवे हवे सुहवगो शूरमिन्द्रं मा हव्यामि शुक्रं बुरहूदमिन्द्रगो स्वस्ति नो मघवाद्दात्वेन्द्रः स्वाहा स्वाहाम्रादारमिन्द्रमवेदारमिन्द्रगो हवे हवे सुहवघो शूरमिन्द्रं वय्यामि शकराम्बुरहूतमिन्द्रगो स्वस्ति नो भगवादाद्वेन्द्रः स्वाहा त्वन्नो अग्ने तव देव वायुभिर्मघो नो रक्षतन्वश्च वन्द्य त्रादातो कस्य तनये गवामस्य निमे खग्गो रक्षमाणांस्तव वृदे स्वाहा ॐ त्वन्नो अग्ने तव देव पायुभिर्मघो नो तक्षवन्यत्रातातो कस्य तनये गवामस्य निभे खग्गो रक्षमाणस्तव व्रते स्वाहा ॐ जमाय त्वाङ्गिरस्वदे पितृमते स्वाहा स्वाहा घर्माय स्वाहा घर्मः पितरे स्वाहा ॐ यमाय त्वाङ्गिरस्पदे विद्रमदे स्वाहा स्वाहा घर्माय स्वाहा घर्मः विद्रे स्वाहा असुन्वन्तमयजमानमिच्छस्थेनस्येद्यामन्विहितस्करस्य अन्यमस्मदिच्छसा तत्या नमो देवी निरते तुभ्यमस्तु स्वाहा ॐ असुन्वन्तमयजमानमिच्छस्ते नस्येद्यामन्वेः तस्करस्य अन्यमस्मद्विच्छसात इत्या नमो देवी निरते तुभ्यमस्तु स्वाहा ॐ तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अयडमानो वरुणे हवोद्युरुषग्गो समान आयोः प्रमुखीः स्वाहा ॐ तद्वाजामि ब्राह्मणा वन्दमानस्तदा धात्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोद्युरुषग्गो समान आयोः प्रमुखीः स्वाहा आनो नियुद्भिः शतीनिभिरध्वरघो सहस्रिणीभिरवयामहि वायो अस्मिन् स्तवने मादयस्व
जूयं पात स्वस्तिभिः सदा नः स्वाहा ओम आनो नियुद्भिः शतिने बीरध्वरगो सहस्रिणी बीरूपयाहि जग्नं वायो अस्मिन् सवने मादयस्व जूयं पात स्वस्तिभिः सदा नः स्वाहा ॐ वयग्गो सोमव्रते तव मनस्तनूखुबिभ्रतः प्रजावन्तः सचेमहि स्वाहा यज्ञो सोमव्रते तव मनस्तनूः विव्रतः व्रजावन्तः सचेमहि स्वाहा तमीशानं जगदस्तस्तु कस्पदेन्द्रियाञ्जिन्वमवसि हूमहि वयं वा ऊखानो जथा वेदसामसदृद्धे रक्षिता वायुरदब्धः स्वस्तये स्वाहा ईशानं जगतस्तसुखस्पतिन्धियं जिन्वमवसे हूमहे वयं मा भूखानो जथा वेदसामसुवृद्धे रक्षिता पायुरदब्धः स्वस्तये स्वाहा ॐ अस्मे रुद्रामे हना पर्वतासो वृत्रहत्ये परहूतौ सरोखाः च शग्गो सते स्तुवते दायि पज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः स्वाहा ओम समे रुद्रामे हना पर्वतासो वृत्रहत्ये वरहूतो सजूखाः जहगो सते स्तुवते दायि पज्र इन्द्रज्येष्ठा अस्मा अवन्तु देवाः स्वाहा स्योनो पृथिवीनो भवान्द्रक्षरा निवेशानि यच्छानः शर्मसप्रधाः स्वाहा ॐ ज्योना पृथिवीनो भवान्द्रक्षरा निवेशानि यच्छानः शर्मसप्रधाः स्वाहा चतुष्षष्ठी योगिन्यै नमः स्वाहा स्वाहा चतुष्षष्ठी योगिन्यै नमः स्वाहा ॐ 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 चतुष्षष्ठी भैरवाय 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 नमः स्वाहा ॐ या श्रीः स्वयं सुकृतिनां भवनेश्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सुधां कुलजनं प्रभवस्य लज्जा तां त्वां तस्म परिपालय देवी स्वाम् शिव उवाच देवी त्वं भक्तसुलभे सर्वकार्यविदायिनी खलु हि कार्यसिद्ध्यर्थमपायं ब्रूहि यत्तदा देव्युवाच शृणु देवा हरे। प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यमम्बा स्तुतिः प्रकाश्यते अस्य श्री दुर्गा सप्तश्लोकी सूत्रमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दा महाकाली महालक्ष्मी महासर्वज्यो देवताः दुर्गा प्रत्यर्थां सप्तश्लोकी दुर्गा पाठे विनियोगः स्वाहा स्वाहा ज्ञानिनाम
विचितांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गेष्वतारथिभीतिमथे जन्तोहोद्वद्यद्भुतामतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिकात्मधन्या सर्वोपकारकरणाय सदादृदिद्धा मङ्गलमङ्गल्ये शिवे सर्वार्थसार्थिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते शरणागतदीनार्दापरित्राणापरायणे सर्वजाति हरे देवी नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वाशक्ति समन्विते वयव्यास्त्राहिनो देवी दुर्गे देवी नमोस्तुते रोगानशेषानपहंसि दुष्टारुष्टादुगामान् सकलानभीष्टान् द्वामाश्रितानान् विपन्नराणां द्वामाश्रिताय श्वेतां प्रयन्ति सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्याम् अस्मद्भैरी विनाशनाम् सप्तश्लोकी दुर्गा ओं तत्सज्जगदम्बार्पणमस्तु स्वाहा ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भविष्यति ॐ सती साध्वी भव प्रीता भवानी भवमोचनी आर्या दुर्गा जया जयात्रिणी त्रिशूलधारिणी पिनाकाधारिणी दिदराचण्डघण्टा महादपा मनोबुद्धिरहङ्काराजितरूपाजिताजिते सर्वमन्त्रमयी सत्ता सत्यानंद स्वरूपिणी अनंता भाविनी भव्या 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 सदा गतिः शाम्भवी देवमाता च रत्ना रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णाज बाटला बाटलावते वट्टाम्बरपरिधानाकलमञ्जीररञ्जिनी उमेया विक्रमा क्रूरा सुंदरी सुर सुंदरी वना दुर्गा च मातंगी मतंग मुनि पूजिता साम्ये माहेश्वरी चन्द्रे कौमारे वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षणि ज्ञानाग्र्या नित्या च बुद्धिदा बहुला बहुल प्रेम सर्ववाहन वाहना शुंभ शुंभहननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्ड विनाशिनी सर्वासुर विनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेक शत्रद्राज अनेक सर्जधारिणी कुमारी जैककन्या च कैशोरी युवती यतिः प्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रे तपस्विनी नारायणी भद्रकाले विष्णुमाया जलोदरी शिवदूते कराले च अनन्दा परमेश्वरी कात्यायनी तथावित्री प्रत्यक्षा ब्रह्मवादिनी या इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायामयमस्ति नमेव च चतुर्वर्गं तथा चान्ते लपेन् मुक्तिं च शाश्वते कुमारीं पूजयित्वादो ध्यात्वा देवीं सुरेश्वरीं पूजयेत्परया भक्त्या पठन्नाम शताष्टकाम् तस्य सिद्धिर्भवेत् देवी देवी सर्वसूरैरपि राजानो दास्यां राज्यश्रियम् अवाप्नुयात् घोरोचनालङ्कृतं गुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्यन्त्रं विधिना विधिज्ञो भवेत् सदा धार्यते पुरारिः भौमावास्यानिशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रापटस्तोत्रं स भवेत् सम्पदां पदां दुर्गाष्टोत्तरशतनां स्तोत्रं ॐ तत्सज्जगदम्बार्पणमस्तु स्वाहा स्वाहा शोधयामि नमः स्वाहा विद्यातत्त्वं शोधयामि नमः स्वाहा क्लीं शिवतत्त्वं शोधयामि नमः स्वाहा क्लीं क्लीं सर्वतत्त्वं शोधयामि नमः स्वाहा श्रीचण्डिकाया ब्रह्मवसिष्ठ विश्वामित्र शाप विमोचन मंत्रस्य वसिष्ठ नारद संवाद सामवेदाधिपति ब्रह्मांड ऋषयः सर्वेश्वर्यकारिणी श्री दुर्गा देवता चरित्र त्रयं बीजं ह्रीं शक्ति त्रिगुणात्म स्वरूप चण्डिका शाप विमुक्त मम संकल्पित कार्य सिद्ध्यर्थे जपे पाठे होमे विनियोगः स्वाहा ओम ह्रीं रथस्वरूपिण्ये मधुकैटभमन्त्रिण्ये ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम ह्रीं बुद्धिस्वरूपिण्ये महिषासुरनाशिन्ये ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम रक्तस्वरूपिण्ये महिषासुरमर्दिन्ये ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम तुम सुधास्वरूपिण्ये देववन्दिताय ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम झामछायास्वरूपिण्ये दूतसंवादिन्ये ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम शम शक्ति स्वरूपिण्ये ध्रुमलोचनघातिन्ये ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम तुम दृशास्वरूपिण्ये चण्डमुण्डवदकारिण्ये ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम शां शान्तिस्वरूपिण्ये रक्तबीजवदकारिण्ये ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम झाम जाति स्वरूपिण्ये निशुम्भवदकारिण्ये ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम लं लज्जास्वरूपिण्ये शुम्भवदकारिण्ये ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम झाम शान्तिस्वरूपिण्ये देवदूते ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम श्रम श्रद्धा स्वरूपिण्ये सकल फलदात्री ब्रह्मवसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम काम कांति स्वरूपिण्ये राजवरप्रदाये ब्रह्मवसिष्ठ विश्वामित्र शापादिमुक्ता भव ओम मातृस्वरूपिण्ये नरकलमयीं
सहिताय ब्रह्मवशिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम ह्रीं श्रीं दुम दुर्गायै सर्वेश्वर्यकारिण्यै ब्रह्म वसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम ऐं ह्रीं क्लीं नमः शिवाय अभेद्य कवच स्वरूपिण्ये ब्रह्म वसिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम ग्रीं काल्ये कालीरीं भट् स्वाहाय ऋग्वेद स्वरूपिण्ये ब्रह्म वशिष्ठ विश्वामित्र शापात् विमुक्ता भव ओम ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती गुणात्मिकायै दुर्गादेव्यै नमः इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्यादेव न संशयः मन्त्रं न जानाति चण्डीपाठं करोति आत्मानं देवदातारं क्षीणं कुर्यान्न ठण्डया वस्य श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप चंद चामुंडा देवतांगन्या सूक्तमात्रो बीजम दिग्बंध देवतास्तत्वं श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोगः ओम नमश्चण्डिकायै स्वाहा मार्कण्डेय उवाच स्वाहा मार्कण्डेय उवाच ओं यद्गुह्यपरं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विभ्र सर्वभूतोपकारकं देव्यास्तु कचं पुण्यं तच्छृण्वस्व महामुने प्रथमं शैलपुत्रे च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डेति कुसुमाण्डेति चतुर्थका पंचमं स्कंदमादेति षष्ठं कात्यायनी च सप्तमं कालरात्रिति महागौरीति अष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकृताः उत्कन्येते नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भर्यार्था शरणं गतः न तेषां जायते किञ्चित् अशुभं रणसङ्कटेनापदं तस्य पश्यामि शोकदुःखाभयं नहि स्तु भक्त्या स्मृतानूनं तेषां वृद्धे प्रजायते दे त्वां सरसि देवीशे रक्षते तान् संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना इन्द्रिगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया शतरूपाधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता केता मातरः सर्वाः सर्वयोग समन्विता नानाभरण शोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा दिव्यक्रोध समाकुलः शङ्खं चक्रं गदां शक्तिं हलं च सुलायुधम् कैटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानिद्धं देवानां जाहिताय वे नमस्तेस्तु महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवी दुष्पृश्ये शत्रूणां भयवर्धिनी प्रत्यं रक्षतु मामेन्द्रि अग्नेयामग्निदेवता दक्षिणे मधुवाराहे निरुत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी नित्यां पादु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत दस्ताद्वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डाशौ वाहना जया मे जागृतः पातु विजया पातु पृष्ठतः अजितावम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षे दुमापुट्नी व्यवस्थिता मालाधरे ललाटे च भ्रो रक्षेत् यशस्विनी त्रिनेत्रा च भ्रोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोद्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले दुशङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधुरे च अमृतकला जिह्वायां च सरस्वती दत्तां रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहि कण्ठे नलिका नलकूपरे स्कन्दयो खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षोत्कृक्षो रक्षे कुलेश्वरी तनौ रक्षेन् महादेवी मनशोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभो च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी उभयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलीश्री रक्षेत् पादाधस्थलवासिनी कान्तृष्टाकराली च केशांश्यपूर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमजावसामास्य न्यस्तमेधांसि पार्वती यन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणि तदा ज्वालामुखे नखज्वालामभिद्याः सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा अहङ्कारमदो बुद्धि रक्षेन्मे धर्मधारिणी प्राणापानुदाभ्यानां बुधानां च समानकं वज्रस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसरूपे च गन्धे च सप्ते स्पर्शे च योगिनी सत्त्वं रजतमश्चैव रक्षिन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशाकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी पुत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेत् महालक्ष्मी भार्यां रक्षतु भैरवी पन्तानं सुपदा रक्षेत् मार्गं क्षेमकरी तथा राज्यद्वारे महालक्ष्मीर्विद्या सर्वतस्ता रक्षाहीनं तु यत्स्थानं वर्जितं कवने जनतु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदामेकं न गच्छेत्तु यदिच्छेदुपमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकार्मिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्यसे भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्व पराजितः त्रैलोक्ये तु पूज्यः कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं य पुरुषेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य
लोकेश्वापराजिता जीवेद वर्ष शतं साग्रामपमृत्यो विवर्जितः पश्यन्ति व्याधाय सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषा अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराख्यचरश्चैव जलजाश्चोपदेशिका सहजाकुलजा माला डाकिनी शाकिनी तथा अंतरिक्ष चराघोरा डाकिन्यश्च महाबलः ग्रहभूता विशासाश्च लोकगन्धर्वराक्षसा ब्रह्मराक्षसवेदाला कुसुमाण्डा भैरवादयः पश्यन्ति दर्शनास्तस्य कवचे हृदि संसदे मानोन्नतिर्भवित्राज्ञं स्तेजो वृद्धिं करम्बरा यशरावर्ते सोऽपि कीर्तिमण्डित भूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं दत्ते शेषे लवणकाननं तावत् तिष्ठन्ति मेदिन्यां सन्तति पुत्रपौत्रकी देहान्ते परमं स्थानं यच्छुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ स्वाहा ज्ञानोचमों तत्सत् श्री जगदम्बार्पणमस्तु ओमस्य श्री दुर्गा अर्गलास्तोत्र मंत्रस्य विष्णु ऋषि अनुष्टुप चंद श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठांगत्वेन जपे विनियोगः स्वाहा चंडिकाये मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्र काली कपालिनी दुर्गा ब्रह्मा शिवा धात्री स्वाहा सुधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रे नमस्तुते मधुकैटभविद्रा विविधध्रुवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनाशे भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्त बीजावदे देवी चंड मुंड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्रक्षस्य मर्दिनी रूपं देहि जयं देहि शो देहि द्विषो जहि वन्दिता त्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपचरिते सर्वशत्रु विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देव्या सर्वदा भक्त्या चंडिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वक त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि शो देहि द्विषो जहि चण्डिके सततं यत्त्वामर्चयन्ति ह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि द्विषितां नाशं विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि शो देहि द्विषो जहि सुरासुर शिरोरत्न निदृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं शतवन्तं लक्ष्मीवन्तं जनं गुरुरूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचंड दैत्य दर्पग्ने चंडिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि शो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानादा संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इंद्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्डोर्दण्डादित्यदर्प विनाशिनी रूपं देहि जयं देहि शो देहि द्विषो जहि देवी भक्तजनोद्दाम दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं दारिणीं दुर्गसन्धारा सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सतु सप्तशतीं संज्ञां वरं वाप्नोति सम्पदाम् ॐ अर्गलास्तोत्र जगदम्बार्पणमस्तु स्वाहा ॐ कीलकमन्त्रस्य शिवऋषि अनुष्टुप छन्द श्री महा सरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तदश पाठाङ्गत्वेन जपे ओमे विनियोगः स्वाहा नमश्चण्डिकायै मार्कण्डेय उवाच ओं विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषेषेण प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानय्यान् मन्त्राणां विकीलकं स्वभिक्षं वाप्नोति सत्यं जाप्य तत्परः सिद्ध्यन्त्योजाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतं देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुट्टाटनादिका समग्राण्यपि सिन्धन्ति लोकशङ्काविमामरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शो स्तोत्रं वेचनिकायास्तु तच्च गुप्तं चकारसः समाप्तेन च पुण्यस्य तं यतावन्नियन्त्रणा सोऽपेक्षेमो वाप्नोति सर्वमेवं न संशयः कृष्णाम्नाय चतुर्दश्यामष्टम्यां वा समाहितः प्रतिगुण्डादेनान्यथेषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलिता यो निष्किलां विधायेनां नित्यं जपति संस्फुटं स सिद्धः स गणसोऽपि गन्धर्वो जायते नरः न चैव्याप्तस्य भयं वापि ह जायते नापमृत्युवशं याति मृतो मोक्षं वाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनशति ततो ज्ञातव्य सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादीति यत् किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन
लभ्यामिदं शुभम् शनेस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्राभिः ततः प्रारभ्यमेव दात् ऐश्वरी मित प्रसादेन सौभाग्यारोग्य संपदः शत्रुहानि परो मोक्षः स्तूयते सन किं जनैः ओ दिव्याखिलकमुं तत्सत् श्री जगदम्बारमणमस्तु स्वाहा ॐ रात्रित्याज्यस्य सुक्तस्य कुशिकः सौभ्रो रात्रिर्वा वृद्वाजो ऋषिः रात्रिदेवता गायत्री छन्दः देवी महात्म्य पाठे विनियोगः स्वाहा रात्रिव्यक्षदायति पुत्रादिव्यक्षभिः विश्वादिश्रियोदिता ओर्वप्रामृत्यो निवदो दिव्युद्युतः ज्योतिषा बदते तमः निरुस्वसारमस्कृतोषधं दिव्यायति अपे दुहासते तमः स्वानोऽद्य यस्यावयं नेतिविगं दुक्ष्महि वृक्षेण वसतिं वयः निग्रामा सवीक्षिता निपत्वत्तो निपक्षिणः निश्चयेन सचिरत्ना यावया वृग्यं मृगं यवनतेन मृम्यधानः सुतरा भवा उपमापि विषत्तमः कृष्णव्यक्तमस्थितौ शरुणेव यातया उपदे गायवाकरं बृहस्पतिर्दिवः रात्रस्तोमं न जिज्ञुषे स्वाहां विश्वेश्वरीं जगद्धात्रे संवारकारणीं निद्रां मगवतीं विष्णोर्दुलां देदस प्रभुः वाच त्वं स्वाहा त्वं सुधा त्वमेव षट्कारः स्वरात्मिका सुधा त्वम् अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रस्था नित्याय अनुच्यते अविशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा स्वाहा त्वये यद्धार्यते विश्वं त्वये यत्सुचते जगत् त्वये यत्पाल्यते देवी त्वमुच्यन्ते च सर्वदा वेदरुड्डो रुट्टिरूपा त्वं स्थितिरूपा च पालने तथा सम्मतिरूपा ते जगतोऽस्यादिकन्मये आद्या महामाया महामेधा महास्मृति महामोहा जगन्मती महादेवी महासुरी प्रकृतिं सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्महोरात्रिशदारुणा त्वं श्री त्वमेश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्तिः शान्तिरेव च शूलिनी घोरागदिनी चक्रिणी तथा संगिनी चापिणी बाणाभुषण्डी वर्गायुधा संयतराधीश संयभ्यस्तुति सुन्दरी परापराणं परमात्ममेव परमेश्वरी यच्च किञ्चित्त्वजिदस्तु सदा सद्वाखिलात्मिके तत्सर्वस्य शक्ति सा त्वं किं सूयते तदा त्वया जगत्सृष्टा जगत्पाददेयो जगत्सोपेन्द्रावशं नीता कस्त्वां सोदो महेश्वरः विष्णोः शरीरग्रहणमहमीशानेवताकारदाति यतो तस्वां गातो त्वं शक्तिमान् भवेत् सत्त्वमित्तं प्रभावै स्वैरुदारे देवी संसदा मोहयैतो दुरादृशा वसूरो विदुगैटभौ प्रबोधं च स्वामी नियतामच्युतो लघु बोधस्य कृतामस्य हन्तुमेतौ महासुरो स्वाहा ॐ सर्वे वै देवादेवी मुदस्तोकासि त्वं महादेवी सा प्रविद्दाहं ब्रह्मस्वरूपिणे मत्तः प्रकृते पुरुषात्मकं शून्यं जगत्शून्यं च शून्यं च आनन्दोऽहं विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्यहं पंचभूतानि अहम् अखिलं जगत् वेदोऽहं विद्याहम् अजाहम् अनजाहम् अधश्चोर्धं च तृतीयं चाहम् अहं रुद्रे बिर्वसविश्चरामि अहमादित्ये ऋतविश्वदेवैः अहं मित्रावरुणावो बिभर्मि अहम् इन्द्राग्नि अहम् अश्विनावो अहं सोमं दष्टारं भूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माण्डमत प्रजापतिं ददामि ददामि द्रविणं विस्मृते सुप्रावि यजमान आयुष्मते अहं राष्ट्रीयसङ्गमनि विश्वनां च कृतुषि प्रथमाज्ञानाम् अहं वेसु वेपितरमस्य मूर्धन्वं योद्धसन्तः समुद्रे य एवं वेद स देवीं सम्पदवाप्नोति ते देवा ब्रुवन् नमो दिव्ये महादिव्ये शिवायै सुतं नमः नमः प्रकृत्यै विद्रायै नियताः प्रणतास्मता अहमग्निवर्णां तपसा ज्वलन्तीं वेरोचनीं कर्मफले चतुष्टां दुर्गां देवीं शरणं प्रपद्यां हे सुरनाश्येते नमः देवी वाचमध्यन्त देवादां विश्वरूपा पशवो वदन्ति सान्नो मन्त्रेशमुर्जां दुहानादेनुर्वागत्मानुपसुष्टुदैतो कालरात्रिं नमस्तुतां वैष्णवीं स्कन्दमातरां सरस्वतीं मदितिं दक्ष दुहितरं दमामः पावनां शिवा महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् जनिष्ठ दक्षया दुहिता तव तां देवान्वजायन्त भद्रामृतबन्धवः कामो योनिः कमलावज्रपाणिर्गुहा मातरिष्वा ब्रह्मेन्द्रा पुनर्गुहा सकलामाया च पुरुज्येषा विश्वमादादिविद्यो एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा शेषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्तेऽस्तु भगवते मातरस्मान् पाहि सर्वतः शेषाष्टो वसवः पार्वदेवदये हर हर महादेव नमस्ते अस्तु भगवती मातृस्मान् पाहि सर्वतः शेषाष्टो वसवः शेषे एकादशरुद्राः शेषा द्वादशदित्याः शेषे विश्वे देवाः सोमपाश्च शेषा यदुदनसुरक्षन् शिविषा यक्ष्या सिद्धाः शेषा सत्वरजस्मान् शेषा ब्रह्मविष्णुरूपिणी शेषा विष्णु नमः शेषा ग्रहनक्षत्र ज्योतिषी कलाकाष्ठदिकालरूपिणी तामं प्रणोमि नित्यम् बोल बाबा बहरणे पापहरणीं देवीं मुक्तिमुक्तिप्रदायिनीं आनन्दां विजयं शुद्धं शरणीयं शिवदां शिवां वियतिकारसंयुक्तामिति होत्र समन्वितमूर्तिनुसुतं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मायतया शुद्धिते दिशा जायन्ते परमानन्दमया ज्ञानाम्बुराशयः माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्र समन्वितं सूर्यो वाम श्रोत्रबिन्दु संयुक्तष्टा तृतीयक नारायण सम्मिश्रो वायुश्चातुर्यक्तदा विच्छेदवारणकोऽस्याहं महज्ञानन्ददायक
मण्डिरकवध्यस्तां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यं वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामधुकं भजे नमामि त्वां महादेवी महाभय विनाशिनीं महादुर्गाशमनीं महाकारुण्यरूपिणी यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अग्नेयाय यस्यान्तो न लभ्यते तस्मादुच्यते अनन्दाय यस्य लक्ष्यं नोपलभ्यते तस्मादुच्यते लक्ष्याजनं नोपलभ्यते तस्मादुच्यते यदा एकेव सर्वत्र वर्तते तस्मादुच्यते एकाएकेव विश्वरूपिणे तस्मादुच्यते नेकाद एवोच्यते अग्नेयानन्दालक्षाजैकानिकेति मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवी दुराचार विघातिनीं नमामि भोवितोऽहं संसारवतारिणीम् इदमतर्षिषं योदिते स पञ्चावतर्षिषफलमाप्नोति इदमतर्षिषं ज्ञात्वा योर्चां स्थाप्यति शतलक्षं प्राप्त्वा सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिः स्मृतः આગળ બોલો दशवारं पठेद्यस्तु सद्यभावे प्रमुच्यते महादुर्गाणि तरति महादेव्यावसादतः सायमदीयानो दिवस्कृतं पापं नाशयति प्रातर्दीयानो रात्रिकृतं पापं नाशयति सायं प्रातः पर्यञ्जानो पापो भवति निशीथे दुर्यसञ्ज्ञायां दत्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां दत्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां दत्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्या महादेवी सन्निधो दत्त्वा महामृत्युं दर्दीय सा महामृत्युं दर्दीय एवं वेदाद्योपनिषदा स्वाहा હવે ભાઈઓએ અમે જે પ્રમાણે કરતા જઈએ એમ ચાળા પાડતા જવાના ફાવે તો કરવાનું નહીતર બે હાથ જોડીને પગે લાગી જવાનું ओम अस्य श्री नवारण मंत्रस्य ब्रह्म विष्णु रुद्रारुषय गायत्री श्री गुणुष्टम छंदांसी श्री महाकाली महालक्ष्मी महासरस्वती देवताएं बीजम ह्रीं शक्तिं क्लीं कलकं श्री महाकाली महालक्ष्मी महासरस्वती पित्यर्थे जपे पाठे होमे विनियोगः ब्रह्म विष्णु रुद्र ऋषिभ्यो नमः शिरसे गायत्री श्री गुणुष्टम छंदेभ्यो नमः मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः हृदये बीजाय नमः गुह्ये शक्तये नमः पादयोः तिलकाय नमः नाभो ऐं ह्रीं क्लीं चामुण्डायै विच्चे करसंशोध्याय मंगुष्टाभ्यां नमः ह्रीं दर्जनेभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ओम चामुण्डाय नागाभ्यां नमः विच्चे कनिष्ठिकाभ्यां ऐं ह्रीं क्लीं चामुण्डाय विच्चे करतलकरवृत्ताभ्यां नमः ऐं हृदयाय नमः ओम ह्रीं श्री स्वाहा शिखाय गौषटा चामुण्डाय गौजाय हो विच्चे नेत्रत्रयाय ऐं वौषधाय ह्रीं क्लीं चामुण्डाय विच्चे अस्त्राय भटात् ॐ ऐं नमः शिखाय ह्रीं नमः दक्षिणनेत्रे क्लीं नमः वामनेत्रे ओम जां नमः दक्षिणकर्णे ॐ नमः वामकर्णे ओम नां नमः दक्षिणनासापुटे क्लीं नमः वामनासापुटे ओम ह्रीं नमः मुखे क्लीं नमः गुह्ये ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ऐं नमः ऐं नमः ह्रीं नमः ओम ह्रीं नमः क्लीं नमः क्लीं नमः चामुण्डायै नमः चामुण्डाय नमः विच्चे नमः चे नमः ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे खड्गं चक्रगदेषु जावपरिगां शूलं भुषुण्डिं शिरः शङ्खं संदधतिं करं स्त्रीणां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पादधिकां सेवे महाकालिकां यामस्तोस्तुभिदे हरौ कमलजो हन्तं मधुं कैटवाम् अक्षस्त्रकपरशुं गदेषु कुलेशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं सर्वजं घण्टासुराभाजनां शूलं पाशुदर्शने च ददतिमस्ते प्रसन्नानां सेवे सेरभवर्तिनी मे महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनो सायकमस्ताब्जे दद्धिं खण्डान्तविलसच्छीतां सुतुल्यप्रभां घोरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुबले शुम्पादिदेत्यार्दिने ओम ऐं ह्रीं अक्षमालिकाय नमः मां माले महामाये सर्वशक्ते स्वरूपिणे तद्वर्गाद्वैन्यज्ञातसमान्मे सिद्धिदावा विघ्नं कुरु माले त्वां गृह्णामि दक्षिणे करे जपकाले सिद्ध्यर्थां प्रसीद मम सिद्धये अक्षमालाधिपतये सुसिद्धिं देहि देहि सर्वमन्त्रार्थसाधिनीं साधय साधय सर्वसिद्धिं परिकल्पय मे स्वाहा ચાલો પરેશભાઈ ચાલો આહુતિ આપતા જાઓ બધાય સ્વાહા સાથે તો જ ફરાળ દેવાનું નતર ચાલુ રાખશું
ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये स्वाहा। ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये स्वाहा। ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये स्वाहा। ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये स्वाहा। ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये स्वाहा। ओम ऐं ह्रीं क्लीं चामुण्डाय विद्ये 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 પરેશભાઈ, ક્લીં પરેશભાઈ, ચામુંડાય વિદ્યે સ્વાહા સાથે બોલતા જાઓ અને એકદમ ધીમા લઈ 20 ની સ્પીડે ગાડી હલાવજો. રોડ ખાડા વાળો છે, ગામડું ગામ છે. ઓમ એમ રીમ ક્લીમ ચામુંડાય વિદ્યે સ્વાહા હા ઓમ એમ રીમ ક્લીમ ચામુંડાય વિદ્યે સ્વાહા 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 ઓમ એમ ઘડીક કોઈને રીમ પાણી ક્લીમ ન દેતા. ચામુંડાય વિદ્યે સ્વાહા ઓમ એમ રીમ ક્લીમ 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 ચામુંડાય વિદ્યે સ્વાહા
ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा स्वाहा ओम बोलो। ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा ओम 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 ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा गुह्यादि गुह्यगोप्त्रित्वां गृहाणात्मं कृतं जपां सिद्धिर्भवतु मे देवी तत्प्रसादाय महेश्वरी बोल श्री कुलदेवी मातनी जय गणेश्वर महादेव की जय उमाकान्त स्मरणं विधीय नमः पार्वती पदये